चरितं रघुनाथस्य शतकोटि प्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्। जयत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जेति सुग्रीवो राघवेणाभिपालितः। दासोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनूमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अद्य हरियाणा संस्कृत अकादमी द्वारा इयं व्याख्यानमाला समायोजिता वर्तते। एतस्यां व्याख्यानमालायां समुपस्थिताः नैके विद्वद्धौरेयाः अथ च संस्कृत अकादम्याः निदेशक महाभागाः संयोजकाः एवं च व्याकरण शास्त्रे परिनिष्ठिताः विद्वांसः। भवतां सर्वेषां साहाय्यं प्राप्य संदेशं च गृहीत्वा अहं व्याख्यान कर्तुम् अत्र उपस्थितोऽस्मि। भवतां सर्वेषां स्वागतम् अहं बारंबारं व्याहरामि। विशेषतः अद्य व्यस्ततायाः महान् कालः। नवरात्रि पर्व विद्यते, आराधना कालः, तत्रापि काश्यां विशेषतः अध्यापन कालः, अध्ययन कालश्च। एतादृशे अत्यंत व्यस्ततमेपि कार्यक्रमे प्रकृतं संदर्भ विषयं स्वीकृत्य व्याख्यानं कर्तुमहं प्रस्तुतोऽस्मि। सायंकाले अध्यापनं विधाय अत्र व्याख्यातुमहं उपस्थितोऽस्मि। विशेषतः अस्माकं अत्यन्तं स्नेहभाजः शिष्याः अशोक कुमार मिश्र महाभागाः यैः मह्यं सन्देशः दत्तः यत् व्याकरण विषये किमपि विशिष्टं व्याख्यानं भवेत्, तत्सर्वम् अनुसृत्यैव अकादमी संस्थाभ्यः मया कश्चन कालः प्रदत्तः, यस्मिन् काले अहमत्र समुपस्थितोऽस्मि। मम व्याख्यान विषयः व्याकरणे तदन्त विधिः। अत्यन्तं रहस्यमयः अयं विषयः, अत्यन्तं प्रसिद्धश्च गूढ़तमश्च गभीरश्च। एतस्मिन् विषये अहं किंचित् वदामि। भवन्तः सर्वे जानन्त्येव यत् सूत्रार्थ प्रसंगे कश्चन विशिष्टः तत्तत् सूत्राणां शाब्दबोधस्माभिः स्वीक्रियते। तस्य अर्थ विषयकस्य बोधस्य ज्ञानाय शब्दद्वारा पदार्थोपस्थितिः अपेक्षिता भवति। किन्तु कथं तेन तत्शब्देन तदर्थस्य उपस्थितिः येन तदन्त विषयकः शाब्दबोधः तत्तत् सूत्रे भवेत् इति जिज्ञास्यं सर्वथा सर्वेषां वैयाकरणानां मनसि उदेति। यथा त्रीणि स्थलानि दृश्यन्ते। एकं स्थलं विद्यते यत्र कश्चन विशेष्यः अस्ति।
तादृशम विशेष्यम आश्रित्य विशेषण बोधकम पदम स्वार्थम उपस्थापयन तदंतमपि उपस्थापयति इति एकम स्थल। क्वचित सूत्रेषु विशेष्य पदं नास्ति। विशेष्याभावे काचित् परिभाषा संस्मर्यते, यया परिभाषया च तदादिः इत्युपतिष्ठते, तम तदादिम विशेष्यं स्वीकृत्य प्रत्ययबोधकं पदं स्वार्थम अबोधयन परार्थम तदंतम बोधयति इति द्वितीयम स्थलम्। क्वचिच्च तदादिद्वयेन तत्तत् प्रत्ययद्वारा तदन्तद्वयस्य बोधः इति तृतीयम स्थलम्। एवं भूतानि स्थल तत्वानि शास्त्रेषु अस्माभिः प्राप्यन्ते। तत्र प्रथमं यद स्थलं मया उपस्थाप्यते, यथा जरस विधायकं जरसादेश विधायकं सूत्रं जरायाः जरसन्नतरस्याम् इत्याकारकम्। इदं सूत्रं विद्यते जरायाः जरसन्नतरस्याम्। तर्हि जरायाः इति षष्ठ्यन्तं पदं वर्तते। जरसिति आदेशबोधकं प्रथमान्तं पदम्, अन्यतरस्यामिति विकल्पार्थकम् अव्ययपदम्। त्रीणि पदानि सन्ति। पूर्व सूत्रतः विभक्तिः आगच्छति, अचि आगच्छति, अंगस्य अधिकारः आगच्छति। यदा अंगस्य अधिकारः आगच्छति तदा पदानां क्रमः तत्र अस्माभिः दृश्यते। जरायाः, अंगस्य, जरस, अचि विभक्तौ एतावान् पदक्रमः। जरायाः, अंगस्य, जरस, अचि विभक्तौ अन्यतरस्याम् इति पदानां क्रमः। क्रमेण उपात्तानां पदानां सत्त्वे तत्तत्पदैः अर्थस्य उपस्थापनं भवति। यदि अर्थस्य उपस्थापनं, तर्हि जरा शब्देन कस्य उपस्थापनं? स्वस्य, आहोषित स्वान्तस्य, आहोषित उभय विधस्य अर्थस्य उपस्थापनं। यदि उभय विधस्य अर्थस्य उपस्थापनं, तर्हि जरा शब्दान्तं जदंगम तस्य, आहोषित जरा भूतं जदंगम तस्य इति अर्थद्वयस्य जरा शब्देन जरा पदार्थस्य, जरा शब्देन जरा शब्दान्तस्य अंगस्य, जरा शब्दान्तस्य निर्जर इत्यस्य, जरा इत्यस्य इति अर्थद्वयस्य उपस्थापनं जरा शब्देन भवति। सर्वैः अवबुध्यते। जरा शब्देन जरा इत्यस्यापि उपस्थितिः, जरा शब्देन जरा शब्दान्तस्यापि उपस्थितिः। यदि जरा शब्देन जरा शब्दान्तस्य उपस्थितिः, तदा जरा शब्दान्तस्य निर्जर इत्यस्य उपस्थापने किं बीजम्? जरा शब्देन किं जरा शब्दान्तस्य उपस्थितिश्चेत् तदा विचार्यं जरा शब्दान्त रूप अर्थ निरूपिता वृत्ति किम जरा शब्दे अस्ति? सर्वत्र लोक व्यवहारादिना अस्माभिः सर्वैरेव अनुभूयते यत् जरा पदम जरा इति यान पूर्व्याम सक्तम अर्थ विशिष्टा यान पूर्वी तस्याम सक्तम नहीं जरा शब्दांतार्थ विशिष्टा या आन पूर्वी निर्जर भूता आन पूर्वी तादृश अर्थ विशिष्टा जरा शब्दांत रूपा यान पूर्वी सा तदर्थान पूर्वी निरूपिता वृत्ति जरा शब्दे नास्ति लोक व्यवहारादिना। कथम अस्माभिः विज्ञायते वृत्तिमंतरा यत् जरा शब्देन
जरा शब्दान्तस्य निर्जर इत्यस्य उपस्थापनम उपस्थिति भविष्यति इति प्रश्नः सर्वेषां विदुषां वैयाकरणानां मनसि आगच्छत्येव यत् वृत्तिं विना जरा शब्दान्तस्य उपस्थितिः कथं भविष्यति। एतादृशे प्रश्ने जागरूके सति वृत्ति नियामकं सूत्रम् इदानीं स्मर्यते। संज्ञा सूत्रम् जेन वृत्तेः नियन्त्रणं भवति। कस्य पदस्य तत्तदर्थ विशेषे निरूपिता च वृत्तिः कस्य पदस्य कुत्र कुत्र अर्थे विद्यते। एतादृश वृत्ति नियामकत्वेन संज्ञा सूत्रं विवक्षितं भवति। यथा वृद्धि पदम यदि आदैच रूपे अर्थे सक्तम एतादृशी या वृत्तिः तस्याः वृत्तेः नियामकं यथा वृद्धिरादैच सूत्रम् अस्माभिः संस्मर्यते तद्वदेव जरा पदम जरा शब्दान्ते सक्तम एतादृशार्थ निरूपिता या वृत्तिः तस्याः वृत्तेः नियामकं सूत्रं किं वर्तते इति जिज्ञासायाम् येन विधिस्तदन्तस्य इति सूत्रं प्रथमं संस्मर्यते। यदि इदं सूत्रं येन विधिस्तदन्तस्य इति तदन्तस्य तदन्तार्थे शक्ति नियामकं पाणिनि संकेत संबंधेन तत्तत्पदानां तदन्ते शक्तिः तर्हि कीदृशानां पदानां तदन्ते शक्तिः इति प्रथमं विज्ञेयम्। कथं भूतानां पदानां तदन्ते शक्तिः इति विचार्यम्। यावत् येन विधिस्तदन्तस्य सूत्रार्थस्माभिः सम्यक्तया न विचार्यते तावन्नैव विज्ञातुं शक्यं यत् एतादृशानाम् एवं भूतानां पदानां स्वस्य स्वान्ते वा शक्तिः इति विज्ञातुं सर्वथा दुस्सकं वर्तते। एतादृशं ज्ञानं सर्वथा दुस्सकं वर्तते। अतः अवश्यम् एवं विज्ञेयं यत् कथं भूतानां पदानां स्वस्य स्वान्ते वा वृत्तिः एतद् विज्ञानाय एतस्य सूत्रस्य संज्ञा सूत्रस्य विशिष्टार्थस्माभिः कर्तव्यः। विशिष्टार्थ योजनायां सूत्रार्थः इदानीं विचार्यते। येन विधिः तदन्तस्य इति सूत्रे त्रीणि पदानि सन्ति। येन इति तृतीयान्तं पदं तृतीया विभक्त्यन्तं विधिः विधानं भावे घी प्रत्यांतं प्रथमान्तं पदम् एवं तदन्तस्य इति षष्ठ्यन्तं पदम् येन विधिस्तदन्तस्य। तर्हि येन विधिः इति संज्ञा वर्तते। येन विधिः संज्ञा वर्तते तदन्तस्य इति संज्ञी। तदन्तस्य येन विधिः बोधकम् इति प्रथमं सूत्रार्थः। यथा अणद्युत् सवर्णस्य अणद्युत् बोधकम् तर्हि अणद्युत् इति संज्ञादलं सवर्णस्य इति संज्ञिदलं। तदवदेव येन विधिस्तदन्तस्य तदन्तस्य बोधकं येन विधिः। यद् यद् बोधकं तत्तत् संज्ञादलं यः यः बोध्यः सः सः संज्ञिः यद् यद् बोध्यं तत्तच्च संज्ञिदलं। तर्हि तदन्तस्य इति बोध्यः येन विधिः इति बोधकः। यदि येन विधिः तदन्तस्य बोधकः एवमेव अर्थः तर्हि येन विधिः इत्यस्य कोऽर्थः। तदा विधानं विधिः इत्यत्र वि उपसर्गक धा धा दुधाई धारण पोषणयोः इति धातुना भावे घी प्रत्यय जेन सिद्ध्यति विधानं विधिः। तर्हि विधानं विधि इति विधानं क्रिया वर्तते। येन इत्यत्र तृतीयान्तं तृतीया विभक्त्यन्तं पदम्। तर्हि कस्मिन् अर्थे तृतीया आगता तस्याः तृतीयायाः कः अर्थः। तर्हि इयं तृतीया कर्णे आगता। कर्णं यद् किंचित् क्रिया निरूपितं भवति का च सा क्रिया यत् क्रिया निरूपितं येन इति पदबोध्यं कर्णं तदा उपस्थितत्वात् विधानम् एव क्रिया विधानक क्रिया यत् क्रिया निरूपितं येन इत्यत्र कर्णं तत् कर्णे इदम्
इयं तृतीया विभक्तिः यद् शब्दाद् आगता। तर्हि यदि करणं यत् येन इत्यस्य अर्थः यत् करणं, तदा सूत्रार्थः प्रथम दृष्ट्या आगच्छति। प्रथम दृष्ट्या येन इत्यस्य अर्थः यत् करणं, यत् करणकं, विधि इत्यस्य अर्थः विधानं, यत् करणकं विधानं बोधकं कस्य तदन्तस्य इति प्रथम दृष्ट्या अयम् अर्थः आगच्छति। यदि यत् करणकं विधानं तदन्तस्य बोधकं, तदा कथम एतस्य सूत्रस्य अर्थ प्रसंगे अर्थ व्याख्या अवसरे महान वैयाकरणः शिरोमणिश्च आचार्यः मध्यवर्तिषु आचार्येषु प्रथम श्रेण्यां यस्य गणना भवति तथा भूतः महान आचार्यः भट्टोजी दीक्षितः सूत्र व्याख्या अवसरे वक्ति विशेषणं तदन्तस्य बोधकम्। तर्हि विशेषणं तदन्तस्य बोधकम्, तर्हि विशेषणम् इति अर्थः कथम् आगतः? सूत्रे विशेषण पदोपस्थापकं न किमपि पदम् उपात्तं वर्तते, जेन विशेषणमिति वृत्तौ अयम् अर्थः आगच्छेत। एतावता अत्र अवश्यं विज्ञेयं सर्वैः विद्वद्भिः यद् विशेषणमिति वृत्तौ कथम् आगतम्। तदा सूत्र व्याख्याने यत् करणकं विधानम् इति आगच्छति। कथम येन इत्यस्य अर्थः यत् करणकं, तस्यार्थः विशेषणम् इति कथम्। तदा विज्ञेयं यत् विधानक्रियायाः यत् करणं, तस्य करणस्य स्वरूपं किं भवति। तत्र तृतीया विभक्तिः कस्मात् आगच्छति? करणबोधकात् प्रातिपदिकात्। करणबोधकात् प्रातिपदिकात् आगच्छति। आहोषित हेतुबोधकात् प्रातिपदिकात् आगच्छति इति तृतीया विभक्तिः अस्माभिः दृश्यते। हेतुवाचकात् पदात् क्रियासन्निधाने करणवाचकात् पदाच्च इति। कः हेतुः भवति, किंच करणं भवति। तर्हि द्रव्यादि विषये निर्व्यापार सव्यापार उभय साधारणो हेतुः भवति। द्रव्यादि विषये द्रव्यादि जनकत्वं हेतोः, हेतुः द्रव्यादि जनको भवति। निर्व्यापारः भवति, सव्यापारश्च भवति। तर्हि निर्व्यापार सव्यापार उभय साधारणो हेतुः द्रव्यादि जनकश्च। द्रव्यस्य गुणस्य क्रियायाश्च। तदि द्रव्यादि जनकत्वे सति निर्व्यापार सव्यापार उभय साधारणत्वं हेतुत्वम् इति हेतौ सूत्रस्य व्याख्यावसरे स्वयमेव दीक्षितो ब्रूते। करणं किं भवति? करण व्याख्यावसरे दीक्षितः कथयति करणं तदेव भवति यद् क्रियामात्र विषयं व्यापार नियतं च यत् तत्करणम्। करणे व्यापारः अवश्यं भवति, क्रियामात्रस्य जनकं करणं भवति। व्यापारवत् क्रियामात्र जनकं यत् तत्करणं भवति। करणं व्यापारवत् भवति, क्रियामात्रस्य जनकं भवति। यदि क्रियाजनकत्वे सति व्यापारवत्वमेव करणत्वम्, अवश्यं करणे व्यापारो भवति। तर्हि अत्र करणं विद्यते यत् करणकं विधानं। तर्हि यत् करणकं विधानम् इत्यत्र करणे अत्र कः व्यापारः? यथा अचो यत् इत्याकारकं सूत्रं वर्तते। अचो यत् इति सूत्रम्। अचो यत् सूत्रम् इति सूत्र व्याख्यावसरे व्याख्याकारः महान् व्याख्याकारः तत्र सूत्रस्य विवरणं करोति, सूत्रं विवृणोति। यत् भगवान् पाणिनिः अचा धातोः यतं विधत्ते। भगवान् पाणिनिः अचा धातोः यतं विधत्ते। तर्हि अचा इति करणं वर्तते।
यदि अचा इति करणं वर्तते तदा एतस्मिन् अचि अकार इकार उकार एवं अर्थस्य बोधकः यः अच् तस्मिन् नचि कथं भूतः व्यापारः विधान क्रिया निरूपितं यत् करणम् अस्मिन् करणे कथं भूतः व्यापारः तेन इदं करणं भवेत् जेन इदं करणं भवेत् एतस्मिन् करणे कथं भूतः व्यापारः यदि व्यापारः नास्ति तदा व्यापारस्य अभावात् नेदं करणं क्रियाजनकत्वेपि करणत्वं नास्ति अतः अत्र व्यापारः अवश्यं कल्प्यः कथं भूतः व्यापारः तर्हि शब्दे इतर व्यावर्तकत्व रूप व्यापार मंतरा अन्यस्य कस्यचित् व्यापारस्य संभवात् अंततः इतर व्यावर्तकत्व रूप व्यापारः एव शब्दे सर्वैः विद्वद्भिः विद्वत्कल्पैः सर्वैरपि विद्वद्भिः विद्वद्धौरेयैः स्वीक्रियते शब्दे इतर व्यावर्तकत्व रूप व्यापारः अंततः अन्यस्य कस्यचित् व्यापारस्य असंभवात् अंततः अयमेव व्यापारः तत्र स्वीक्रियते इतर व्यावर्तकत्व रूप व्यापारः पाणिनिः अचा धातोः यतं विधत्ते इति वाक्ये अचित्यत्र व्यापारः इतर व्यावर्तकत्व रूप व्यापारः यतो हि अचिति इतरं हलं व्यावर्तयति तद स्वभिन्नं हलं व्यावर्तयति यदि इतर व्यावर्तकत्व रूप व्यापारः एव गृह्यते तदा इतर व्यावर्तकत्व रूप व्यापारः सर्वत्र विशेषणे एव भवति विशेषण बोधके पदे एव इतर व्यावर्तकत्व रूप व्यापारो भवति अतः एन पदेन सर्वत्रापि इतर व्यावर्तकत्व रूप व्यापार वत्वेन विशेषणस्यैव सर्वत्र ग्रहणं नान्यस्य एतत् सर्वं मनसि कृत्य एतत् सर्वं स्वारस्यं मनसि निधाय एतादृशं तत्त्वं विविच्य व्याख्याकारः वैयाकरण शिरोमणिः दीक्षितस्तावत् सिद्धांत कौमुद्यां वृत्तौ सूत्र व्याख्यावसरे विशेषणं बोधकं तदन्तस्य इत्यर्थं ब्रवीति तर्हि इदं निश्चितं जातं यद् विशेषणं न केवलं स्वस्य बोधकम् अपितु विशेषणं स्वान्तस्यापि बोधकम् तर्हि विशेषणे स्व स्वान्त एतद् उभयार्थ निरूपिता वृत्तिः विशेषणे भवति अतः विशेषणं स्वस्य बोधकत्वेपि स्वान्त बोधकत्वं वृत्त्यैव भवति यतो हि एतत् सूत्रद्वारा तद् विशेषणे वृत्तिः तावत् संस्थापिता सूत्रैः एतावता स्वान्ति निरूपित वृत्तिमत् इदं विशेषण पदं जातं वृद्धिरादैः सूत्रद्वारा यथा वृत्ति वृद्धौ आदैः निरूपिता वृद्धि वृत्ति संस्थाप्यते वृत्ति उद्बोध्यते तद्वत् अत्रापि विशेषण पदे स्वान्ते निरूपिता वृत्तिः यत्र आगता वर्तते तस्मात् जरा इति न केवलं जरायाः बोधकम् अपितु जरा शब्दः स्वान्तं जरा शब्दान्तमपि बोधयति इति निष्कर्षः आगच्छति इदम् अत्र विचार्यं बहुषु स्थलेषु विशेषणं दृश्यते किंतु तत्र विशेषणं स्वान्तस्य बोधकं न भवति बहुषु स्थलेषु क्वचित् अंगस्य इत्यधिकारः गच्छति तस्य अंगस्य अवयवावयी भाव संसर्गेण कुत्रचित् अन्वयो भवति तत्र विशेषणीभूतं पदं न स्वान्तस्य उपस्थापकम् आहोसित क्वचित् विशेषणम् अंगे अवयवावयी भाव संबंधेन अन्वितं भवति तत्र विशेषणं न हि स्वान्तस्य उपस्थापकम् तर्हि अवच्छेदावच्छेदेन येन विधिस्तदन्तस्य सूत्रद्वारा सर्वेषां विशेषणानां स्वान्ते शक्तिति बोधनं सर्वथा दुःशकं वर्तते असंभवं वर्तते
यदि सर्वेषां विशेषणानां सर्वत्रैव स्वान्तबोधकं तदा बहुषु स्थलेषु अतिव्याप्तिः अति प्रसंगस्य अवसरः आगच्छेत्। अतः अवश्यम् इदमपि निश्चेयं यत् कथं भूतं विशेषणं केन संबंधेन विशेषणं स्वान्तस्य बोधकं केन संबंधेन विशेषणं स्वान्तस्य न बोधकम् इत्यपि विवेचना कर्तव्या। तदा सर्वं विविच्यैव अस्माभिः यत्र प्रतिपाद्यते यत् अभेद संबंधावच्छिन्न प्रतिपादकम् अभेद संबंधावच्छिन्न प्रकारता प्रयोजकं यत् विशेषणम् अथवा अभेद संबंधावच्छिन्न प्रकारता योग्यं यद् विशेषणं तादृशं विशेषणमेव स्वान्तं बोधयितुं क्षमम्। यदि भेद संबंधावच्छिन्न प्रकारता प्रयोजकं विशेषणं तदा न तदन्तं बोधयितुं विशेषणं क्षमं वर्तते। अतः अभेद संबंधावच्छिन्न प्रकारता प्रयोजकीभूतं यद् विशेषणं पदम् अभेद संबंधावच्छिन्न प्रकार योग्यं यद् विशेषणं विशेषणीभूतं पदं तदेव पदं स्वान्तं बोधयति नान्यत् इति नियमने एतादृश नियामकत्व स्वीकारे तत्र यत्र अवयवावयीभाव संबंधेन विशेषणीभूतं पदं वर्तते तत्पदं भेद संबंधावच्छिन्न प्रकारता प्रयोजकं विशेषणं वर्तते तत्र विशेषणं स्वान्तस्य नोपस्थापकं तस्मिन् विशेषणे स्वान्त निरूपिता वृत्तिः एतत् सूत्रद्वारा नैव उद्भाव्यते। अतः इदं निश्चितं जातं यत् अभेद संबंधावच्छिन्न प्रकारता प्रयोजकीभूतं पदमेव स्वान्तं बोधयितुं समर्थं भवति। तथा च यथा सार्वधातुकार्धातुकयोः एतस्मिन् सूत्रे सार्वधातुकार्धातुकाव्यवहित पूर्वत्व विशिष्टस्य इगन्तस्य अंगस्य गुणो भवति एतादृशे अर्थे तत्र इको गुणवृद्धि द्वारा इकः इति षष्ठ्यन्तस्य पदस्य उपस्थापनम् अंगस्य अधिकारः तर्हि इकः अंगस्य इति परस्परम् अन्वयः। अत्र अभेद संबंधेन अन्वयः न भवति बाधात् न हि इक रूपम अंगम भू इत्यत्र मिलिष्यति। अतः इकः इत्यस्य अंगस्य इत्यनेन तस् अभेदेन अन्वयः न सम्प्रति भवितुमर्हति किंतु अभेद संबंधावच्छिन्न प्रकारता अत्र संभाविता वर्तते। अभेद संबंधावच्छिन्न प्रकारतायाः योग्यता इति इत्यत्र वर्तते। कथम अत्र सांभावनिकमपि अभेद संबंधावच्छिन्न प्रकारता प्रयोजकी भूतं पदं ग्राह्यम् यदि अत्र तदंत विधि स्यात् यद्यत्र तदंत विधि स्यात् तदा अवश्यम् इदम् इक पदम् अभेदेन विशेषणम् अंगे स्यात् एतादृश्याः संभावनायाः सत्वात् अवश्यम् अत्र वेन विधिस्तदन्तस्य सूत्रद्वारा अत्र विशेषणं तदन्तम् उपस्थापयिष्यत्येव अतएव इगन्तांगस्य गुणो भवति। एवं भूतं सूत्र व्याख्यानं सर्वैः व्याख्याकृतभिः कृतं सुष्ठुतमं च कृतम् इति एकं संभावित विशेषणीभूतं पदं तदन्तोपस्थापकम् इत्यस्य उदाहरणं मया अत्र भवतां विदुषां समक्षं प्रस्तुतम्। अथ च जरायाः जरसन्नतरस्यामिति सूत्रे जरायाः इति षष्ठ्यन्तस्य अंगे विशेषणं तत्र सिद्धमेव सांभावनिकं नहि सिद्धं जरा इति षष्ठ्यन्तम् अंगे इति अभेद संबंधेन विशेषणत्व योग्यतां बिभर्ति। अतः अभेद संबंधावच्छिन्न प्रकारता प्रयोजकं पदमेव जरा इति पदम् तत्र विशेषणस्य योग्यता तदंत विधेः प्रागेव स्थिति तदंत बोधनात् प्रागपि तत्र अंग पदार्थनिष्ठ विशेषता निरूपित प्रकारता प्रयोजकत्वमस्तेव। अतः अभेद संबंधावच्छिन्न प्रकारता प्रयोजकस्य
जरा शब्दस्य सत्वेन तत्र एन विधिस्तदन्तस्य सूत्रद्वारा यद् विशेषणीभूतं पदं जरा इति पदं तस्य तत्पदं स्वान्ते सक्तम् इति बोधयति। एतावता जरा शब्दान्तं जदंगम तद अवयवस्य निर्दिश्यमानस्य जरसः जरा शब्दस्य जरसादेशः अजादौ विभक्तौ एवं भूतं निष्कृष्ट सूत्रार्थ व्याख्यानम् अत्र संपद्यते। अथ च कुत्रचित् विशेष्यमेव न भवति एतादृशम् स्थलमपि दृष्टं वर्तते। यद् विशेष्यं नास्ति तत्रापि विशेषणं कथं योज्यम् इदं विशेषणं कथं स्यात् येन तदन्तम् उपस्थापयेत्। अयमपि प्रसंगः कुत्रचित् दृश्यते। यथा सेङः संप्रसारणं पुत्रपत्योस्तत्पुरुषेति सूत्रम्। सेङः संप्रसारणं पुत्रपत्योस्तत्पुरुषेति सूत्रं वर्तते। प्रथम दृष्ट्या यदि विचारः क्रियते, प्रथम दृष्ट्या, यतो हि विचारे नैकाः दृष्टयः भवन्ति। एका प्रथम दृष्टि यत् आपाततः विचारः आगच्छति, तदनन्तरं सूक्ष्मेक्षिकया यदा विचारः क्रियते तदा ततोप्यधिका दृष्टिः आगच्छति। ततोपि सूक्ष्मेक्षिकया यदा विचारः क्रियते तदा ततोपि गंभीरः विचारः आगच्छति। तत्सर्वं कुक्षीकृत्य सेङः संप्रसारणं पुत्रपत्योस्तत्पुरुषेति सूत्रे सेङः इति षष्ठ्यन्तं वर्तते। यदि षष्ठ्यन्तं वर्तते तदा कः अर्थः भविष्यति सूत्रस्य? यदि अयमेव अर्थः स्यात् स्यङ् प्रत्ययस्य संप्रसारणं स्यात् पुत्रपत्योस्तत्पुरुषे उत्तरपदे च परतः उत्तरपदयोः उत्तरपदभूतयोः पुत्रपत्योः परयोः तत्पुरुषे वर्तमानयोः सतोः स्यङः इत्यस्य संप्रसारणं स्यात्। अयमेव सामान्यतया सूत्रार्थः स्यात्। एतादृशे सूत्रार्थे संपन्ने परमकारीस गंधी पुत्रः इत्यादौ परमाचार सौकारीस गंध्या इति परमकारीस गंध्या परमकारीस गंध्यायाः पुत्रः परमकारीस गंधी पुत्रः। अत्र परमकारीस गंध्या पुत्रः इत्यत्र उत्तरपदे पुत्रे इत्यस्य सत्वे परमकारीस गंध्या इत्यत्र स्यङः इत्यस्य संप्रसारणं स्यात्। तर्हि परमकारीस गंध्या इत्यत्र यः यकारः वर्तते तस्य यकारस्य संप्रसारणे जाते तदनन्तरं दीर्घे च परमकारीस गंधी पुत्रः यथा सिद्ध्यति तदवदेव अतिकारीस गंध्या पुत्रः अत्रापि संप्रसारणं स्यात्। अतिकारीस गंध्या पुत्रः इति कारीस गंधः इव गंधः यस्याः सा कारीस गंध्या कारीस गंध्याम अतिक्रांतः अतिकारीस गंध्या अतिकारीस गंध्यायाः पुत्रः अतिकारीस गंधी पुत्रः गंध्या पुत्रः। अत्रापि स्यङ् प्रत्ययस्य सत्वे पुत्र रूपस्य उत्तरपदस्य सत्वे च यथा परमकारीस गंधी पुत्रः इत्यत्र संप्रसारणं भवति तथा अत्रापि संप्रसारणं कथं न स्यात्। नात्र तदन्तस्य अवसरः विशेष्यस्य अन्यस्य कस्यचित् विशेष्यस्य असत्वात् इति प्रथम दृष्ट्या सूत्रार्थः सर्वेषां वैयाकरणानां मनसि आगच्छति चेत् तदा वारणीयं यत् अतिकारीस गंध्या पुत्रः इत्यत्र संप्रसारणं कथं न स्यात्। एतस्मिन् प्रसंगे पुनः तदन्त विधेः अवसरः आगच्छति। बहु गभीरः विषयः। समयः मन्येऽहम् अल्पीयान् वर्तते। नाधिकं वक्तव्यं न वा अल्पं वक्तव्यं यद् अपेक्षितं तद् वक्तव्यम् इति धियैव अस्माभिः तदन्त विधि विषये किमपि तत्त्वम् उपस्थापितं। यदि अवसरः चेदस्ति तदा परमकारीस गंधी पुत्रः इत्यत्र यथा संप्रसारणं तिष्ठति तदवत् अतिकारीस गंध्या पुत्रः इत्यत्रापि संप्रसारणं तिष्ठेत। एतस्मिन् प्रसंगे प्रत्ययग्रहणे यस्मात्सवेतस्तदादेः तदन्तस्य ग्रहणम् इति परिभाषायाः विचार प्रसंगः आगच्छति। तदनन्तरं स्त्री प्रत्यय चानुसर्जने एतस्याः परिभाषायाः अपि विचार प्रसंगः आगच्छत्येव। मन्येऽहं भवद्भिः सर्वैः श्रूयते न हि भवतां सर्वेषां विदुषां चित्राणि मया अवलोक्यन्ते येन साहाय्यं प्राप्तं स्यात्। तथापि मनसि कृत्येव यद् भवन्तः अवश्यं
अत्र सन्ति श्रोष्यन्ति शृण्वन्ति च एतम् एनम् अभिलक्ष्यैव अत्र अस्माभिः उच्यते प्रतिपाद्यते च। राजेशः अवसरः अग्रे अस्ति अथ आहोषित समाप्यम स्यात् व्याख्यानम्। गुरुजी समय है गुरुजी। अच्छा समय है, अग्रे अग्रे वक्तव्यम। आम गुरुदेव। अच्छा सर्वैः अवगम्यते। हाँ गुरुजी। तर्हि सेङः सम्प्रसारणमिति सूत्रस्य मया सामान्यतया अर्थः उद्भावितः। सेङः इत्यस्य सम्प्रसारणं स्यात् पुत्रपत्योस्तत्पुरुषे एतादृशे अर्थे कृते तत्र अतिकारी से गन्ध्या पुत्रः इत्यत्रापि सम्प्रसारणं स्यात् आपत्ति। तदा भवद्भिः विचार्यताम्, मयापि विचार्यते। प्रत्यय ग्रहणे यस्मात् स विहितस्तदादेः तदन्तस्य ग्रहणम् इयं परिभाषा सामान्यतया यत्र कुत्रचित् प्रत्ययस्य ग्रहणं वर्तते सूत्रे किन्तु अन्यत् किमपि विशेष्य नास्ति तदा तदादिरेव शब्दस्वरूपतया विशेष्यत्वेन परिभाषया उपस्थाप्यते। यदि तदादिः परिभाषया उपस्थापनं भवति, तदादेः परिभाषया यदि उपस्थापनं प्रत्यय मात्र बोधक पद घटिते शास्त्रे तदादिः उपतिष्ठते तद विशेष्यकश्च तदन्त विधिः। तर्हि प्रत्यय मात्र बोधकं पदं सेङिति सेङिति पदं सेङ स्त्रीत्व रूपस्य अर्थस्य बोधकः प्रत्ययः। तर्हि यदि प्रत्यय बोधकं पदं सेङिति पदं तदा तदादिः उपतिष्ठताम् विशेष्यश्च तदादिः स्यात् सेङिति तत्र विशेषणं स्यात्। यदि तत्र येन विशेष विशेषण भावे संपन्ने सेङः तदादेः संप्रसारणम् एवं भूते वाक्ये जाते विशेषणं वर्तते सेङिति तर्हि तत्र तदन्त विधिः येन विधि तदन्तस्य सूत्रद्वारा तत्र सेङ इत्यस्य सेङ इत्यत्र तदन्त विधिर्भविष्यति। सेङिति प्रत्यय पदं न सेङ इत्यस्य बोधकम् अपितु सेङन्तस्य बोधकं सूत्रद्वारा सूत्रेण इयं शक्तिः आगच्छति। तर्हि कः अर्थः भविष्यति सूत्रस्य? सेङन्त तदादेः सम्प्रसारणं भवति उत्तरपदभूतयोः पुत्रपत्योः तत्पुरुष विषययोः सतोः एवं भूते अर्थे जाते सेगन्तस्य तदादेः सम्प्रसारणम्। तर्हि परमकारी से गंधी पुत्रः इत्यत्र सम्प्रसारणं प्राप्तं न भविष्यति। कथं? सेङन्त तदादिः कारी से गंध्या वर्तते, नहीं परमकारी से गंध्या सेगंत तदादिः। यह सेगंत तदादिः कारी से गंध्या किंतु समुदितम जत पदम वर्तते पूर्व पदम परमकारी से गंध्या अयम समुदाय सेगंत तदादिरेव नास्ति। यदि परमकारी से गंध्या घटकस्य कारी से गंध्या इत्यस्य सेगंत तदादित्वं स्वीकृत्य संप्रसारण क्रियते तदा अतिकारी से गंध्या घटक कारी से गंध्या इत्यस्यापि सेगंत तदादित्वं स्वीकृत्य संप्रसारणं विधीयताम्। का वाचो युक्तिः यत् परमकारी से गंध्या घटकी भूतस्य कारी से गंध्या इत्यस्य सेगन्तस्य तदादेः सत्त्वेन संप्रसारणम् अनुष्ठीयते तदा अतिकारी से गंध्या घटककारी से गंध्या इत्यस्यापि सेगंत तदादित्वम् उररीकृत्य तस्यापि संप्रसारणत्वम् अनुष्ठीयताम् इति प्रश्नः। तदा कथं वार्यते इत्यपि इति प्रश्नः जागर्ति बारंबार। तथा च किं करणीयम् अत्र तदन्त विधि सत्त्वे दोषः। तदा विचारः कर्तव्यः यत् अस्मिन् सूत्रे उत्तरपदस्य अधिकारः आगच्छति। उत्तरपदस्य अधिकारः आगच्छति कुत्र सूत्रे? सेङः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इति सूत्रे। यदि उत्तरपदस्य अधिकारः तर्हि उत्तरपदं यत्किञ्चित् पूर्वपद सापेक्षं भवति, पूर्वपदं च उत्तरपद सापेक्षं भवति। अनयोः परस्परयोः
सापेक्षयोः सतोः उत्तर पदेन पूर्व पदस्य आक्षेपः। यदि उत्तर पदेन पूर्व पदस्य आक्षेपः तर्हि सूत्रार्थः यदि एवं स्यात् स्यङः पूर्वपदस्य तर्हि पूर्वपदस्य इति विशेष्यान्तरत्वम् आगतम्। उत्तरपदेन पूर्वपदस्य आक्षेपे सति स्यङ इति प्रत्ययः पूर्वपदे विशेषणं भवति। तर्हि पूर्वपदस्य विशेष्यस्य सत्त्वे तदाद्यपेक्षया इदं विशेष्यान्तरम्। अतः विशेष्यान्तरस्य सत्त्वे प्रत्ययग्रहणे यस्मात्सवितस्तदादेः तदन्तस्य इति परिभाषया तदादिः तदादेः नोपस्थितिः तदादेः इत्यस्य उपस्थापनं न भविष्यति। यतो हि तत्र उक्तं वर्तते, मूले एव उक्तं वर्तते, असति विशेष्यान्तरे ए प्रत्ययग्रहणे इति परिभाषया तदादिः उपतिष्ठते इति नागेशभट्टः परिभाषेन्दुशेखरस्य मौलिक व्याख्यावसरे एवं प्रतिपादितं नागेशभट्टेन यत् विशेष्यान्तरा सत्त्वे एव तदादिः उपतिष्ठते। सति विशेष्यान्तरे प्रत्ययग्रहण इति परिभाषया तदादिः नोपतिष्ठते। यदि तदा महान व्याख्याकारः भूतिकारः किं ब्रूते तत्र सः कथयति भूतिकारः प्राप्ता प्राप्ति विवेक न्यायेन विशेष्यान्तरस्य सत्त्वे तदादेः उपस्थापनं न भवति सत्यपि, किन्तु तदादित्व धर्म मात्रस्य उपस्थितिः प्राप्ता प्राप्ति विवेक न्यायेन। तर्हि अत्र विशेष्यान्तरं वर्तते पूर्वपदम् इति सिंह संप्रसारणम् इति सूत्रे पूर्वपदं विशेष्यान्तरं वर्तते। विशेष्यान्तरस्य सत्त्वे तदादिः इति धर्मिणः उपस्थितिः न भविष्यति, अपितु धर्ममात्रस्य उपस्थितिः। यदि धर्ममात्रस्य उपस्थितिः तदा सूत्रार्थो भविष्यति तदादित्व विशिष्टं यत् स्यगन्तं पूर्वपदं तस्य संप्रसारणं भवति उत्तरपदभूतयोः तत्पुरुष घटकयोः पुत्रपत्योः परयोः एवं भूतः सूत्रार्थः संपद्यते। एतादृशे सूत्रार्थे संपन्ने तदादित्व विशिष्टं यत् स्यगन्तं पूर्वपदं तदा परमकारीस गंधी पुत्रः अत्र अव्याप्तिः। तदादित्व विशिष्टं किं परमकारीस गंध्या पुत्रः एतद् परमकारीस गंध्या इति कर्मकारीस गंध्या इति तदादित्व विस्यगन्त तदादित्व विशिष्टं स्यगन्तं किन्तु पूर्वपदं नास्ति। यच्च पूर्वपदं परमकारीस गंध्या तच्च तदादित्व विशिष्टं नास्ति। तो यच्च तदादित्व विशिष्टं तच्च पूर्वपदं नास्ति, यच्च पूर्वपदं परमकारीस गंध्या तच्च तदादित्व विशिष्टं नास्ति। अतः लक्ष्ये लक्षणस्य आगमनात् अव्याप्तिः अतिव्याप्तिः तावत् परित्यक्ता अतिव्याप्तिः बारिता अतिकारीस गंध्याय पुत्रः अतिव्याप्ति स्थलं वर्तते परमकारीस गंधी पुत्रः इति लक्ष्यं वर्तते। यत्र सूत्रस्य प्रवृत्तिः आवश्यकी किन्तु लक्ष्ये लक्षणं न गच्छति तस्मात् अव्याप्तिः अतिव्याप्तिः नास्ति। यतो हि अतिकारीस गंध्या पुत्रः इत्यत्र अतिकारीस गंध्या घटक कारीस गंध्या इत्यत्र तदादित्व विशिष्टस्य सत्त्वेपि पूर्वपदं नास्ति। अजच्च पूर्वपदम् अतिकारीस गंध्या इति तच्च तदादित्व विशिष्टं नास्ति। अतः अतिव्याप्त परिहारेपि अव्याप्ति परिहारः दुरुद्धरः इति विषयः तत्र विचार मनसि विचार कुक्षौ आगच्छति। महान् विचारः व्याकरणे एतस्मिन् विषये वर्तते, किन्तु ततोप्यधिकं नैव इदानीं वच्मि। विचारः बहु वर्तते, तथापि संक्षिप्य एतस्य उत्तरम् इदानीं न अस्माभिः उपस्थाप्यते समयाभावात् बहुविचारः। तदन्त विधि विषये व्याकरणे तत्तदस्थलेषु यथा हलङ्ग्याभ्यः दीर्घा सुतिस प्रक्तं हल अत्र ययोश्च परम गार्ग्याणः इति व्यावृत्ति फलम् एतादृशे दृश्यस्थलेषु महान् विचारः तदन्तस्य वर्तते। सर्वेपि श्रोतारः व्याकरण प्रसिद्धाः वर्तन्ते।
व्याकरण वित्ताः वर्तन्ते, किन्तु यन्मनसि अध्ययन अध्यापनावसरे सम्प्रत्येव यद् मया मनसि आगतं तत्त्वमासीत् तत् तत्त्वं मया भवतां पुरतः उपस्थापित। नाधिकं वच्मि, इदानीं समयः सञ्जातः मन्येऽहम्, अत्रैव उक्त्वा अहं विरमामि। सर्वेभ्यः आगतेभ्यः विद्वद्भ्यः आधमर्ण्यं प्रयच्छामि, ददामि च, धन्यवादं च विज्ञापयामि। ये अस्माकं विद्यार्थिनः सन्ति, श्रोतृत्वेन श्रोतुकामनया समागताः सन्ति, तेभ्यः आशीर्वचांसि अहं प्रयच्छामि। एवं च भगवन्तं विश्वनाथं प्रणम्य अस्मिन् महत् पर्वणि, नवरात्र पर्वणि रात्रौ पूजनं वर्तते। अतएव भगवतीं जगदम्बां च वारं वारं ध्यात्वा सर्वेभ्यः धन्यवादं दत्त्वा अहम् अत्रैव विरमामि। सर्वेभ्यो नमः।